श्रियमग्निञ्जन्मानः तमग्निञ्जनुते यजुजमग्निञ्जन्मानः तमग्निञ्जनुते रसा अग्निः वृषाणो सद्यस्फालयेत् अन्येतास्य यज्ञः तस्मान्नानुषज्यः सोत्तरवेदिषु क्रतुषु चिन्वीत उत्तरवेद्याजिज्ञश्चीयते अशुद्वामश्चिन्वीत प्राजापत्यो वा एषोऽग्निः प्राजापत्याः प्रजाः प्रजावान् भवति य एवं वेद संज्ञानं वा एतत् पशोना यदापः पशोनामेव संज्ञाने किञ्चिनुते पशुमान् भवति य एवं वेद आपो वै वृष्टिः पर्जन्यो वर्षको भवति य एवं वेद आमयावी जिन्वीत आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अभिचरज्ञश्चिन्वीत वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रवृति स्तृणतयेनं तेजस्कामो यशस्कामः ब्रह्मवर्चसकामः स्वर्गकामश्चिन्वीत एतावद्भावास्ति यावदेवास्ति तदवरुन्धे सर्वधावेत् अमृतं वा अमृतस्यानन्दरित्यै नाप्सुमोत्रपुरेशं कुर्यात् न निश्चिवेत् न विवसनस्तायात् मुख्यो वा एषोऽग्निः एतस्याग्नेरनभ्यादाहाय न पुष्करपर्णानि हिरण्यं वाधितिष्ठेत् नेरनदिदाहाय न पुष्कर्मस्याश्नीयात् नोदकस्याघातुकान्येन मोदकानि भयन्ति अघातुका आपः य एवं किञ्चिनुते यौजैन देवं वेद इमानुकं भुवनासीषदेम इन्द्रश्च विश्वे च देवाः यज्ञञ्जनस्तन्वञ्च प्रजाञ्च आदित्यैरिन्द्रः सहसीषदातो आदित्यैरिन्द्रः सदनो मरुद्भिः अस्माकं भूत्वविदा तनूना आप्लवस्व प्रप्लवस्व आण्डे भवजमामोह सुखादेन्दुःखनिधन प्रतिमञ्जस्व स्वाम्बुरं परिचयस्वायं भुवा ये शरीराण्यकल्पयन् एते देहं कल्पयन्तो वाचते ख्यास्मदीर्षद उत्तिष्ठतमा स्वप्न अग्निमिच्छध्वं भारताः आज्ञः सोमस्य तृप्तासः ब्रह्म्यो न सौजोषसः युवा सुवासाः अष्टाचक्रानवद्वारा देवानां पूर्वयोज्य तस्यागं हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनारुताम्बुरि तस्मै ब्रह्मज ब्रह्माज आयुकीर्तिं प्रजां ददो विभ्राजमानागुं हरिणि यशसा सम्परिवृता पुरगुं हिरण्मयीं ब्रह्म विवेश पराङ्गिता पराङ्गेत्यज्ञामये पराङ्गेत्यनाशके श्री